ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणहम् अस्य पूर्वां रथमध्याम् अस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान्दुरादर्शा नित्यपुष्टाङ्करीषिणीम् ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमसीमहीं पशूनागुं रूपमन्यस्य मयि श्रीयतां यचः कर्दमेन प्रजा भूता मयि सम्भव कर्धमां श्रियं वाचज मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवीं मातरं श्रियं वाचज मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषाणहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीर्वच्चस्वमायुष्यमारोग्यमाविधात् पवमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ शान्तिः शान्तिः शान्तिः। ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतैयच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमाम् अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्ध्व उदयित्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं ह्यक्रामतो शासनानसने अभीं तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिच्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषां देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्म यद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं परेषि प्रोक्षन्नु पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके चोभयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः
यत्पुरुषं व्यददुः अतिथा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैस्यः पद्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्यां भूमिर्दिशस्त्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्नु यदास्ते धाता पुरस्ताद्यमुदा जहर चक्रप्रविद्वान् प्रदिचश्चतस्रः तमेवं विद्वानमृत ह्य भवति नान्यः पन्थ अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः संवर्तताधीं तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत ह्य भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधाभिजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणां तच्चैयोरावृणीमहे गातुयज्ञायां गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं चन्नो अस्तु द्विपदे चञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः सनः परुषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मा स्वस्तिभिरति दुर्गाणि विश्वां पोश्च पृथिवी बहुला नवुर्वी भवातोकायतनयाय चयोः विश्वानिनो दुर्गः जातवेदस्युन्धुर्ननावा दुरितातिपरिशीम् अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निहुं भुवेम परमाः सदस्थात् सनः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीढ्यो अध्वरेषु सनाच्च होता नव्यस्य सस्यं स्वाञ्च आग्ने तनुवं विप्रयस्वा समभ्यञ्च सौभगमायजस्व गोभिर्जुष्टमयुजो निषक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीन् लोक इहमादयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः। ॐ पृथिवी शान्ता सागिणा शान्ता सामे शान्ता शुचिगुं शमयतु अन्तरिक्षगुं शान्तं तद्वाहिना शान्तं तन्मे शान्तगुं शुचिगुं शमयतु द्यौः शान्ता सादित्येन शान्ता सामे शान्ता शुचिगुं शमयतु
पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तर्दिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिम् आदित्यः शान्तिः चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिम् गौः शान्तिरजाः शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्मः शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तया हगुं शान्त्या सर्वशान्त्या मह्यं द्विपदेषु चतुष्पदेषु शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रेश्च ह्रेश्च धृतश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामाग्श्रेश्च ह्रेश्च धृतश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषुः आविर्गेर्भिर्यदतो नवो नमाप्यायय हरिवो वर्धमानः यदास्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अदते स्यामां ब्रह्म प्रावादिस्म तन्नो माहासीतु ॐ शान्तिः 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 ॐ सन्त्वा सिञ्चामि यजुषा प्रजामायुद्धनं च ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः।